ओम घंटाकर महावीर सर्वव्याधि विनाशकः विस्फोटक भय प्राप्ते रक्ष रक्ष महाबलः यत्र त्वं तिष्ठसे देव लिखितोऽक्षरपङ्क्तिभिः रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवा तत्र नाशभयं नास्ति यान्ति कर्णे जपाक्षराः शाकीभूतवेताला राक्षसा प्रभवन्ति न काले मरणं तस्य न च सर्पेण दर्शते अग्निचोरभयं नास्ति ॐ ह्रीं श्रीं घण्टाकर्णो नमोऽस्तुते ॐ नरवीर ठः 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 स्वाहा ॐ घण्टाकर्णो महावीर सर्वव्याधि विनाशकः विस्फोटक भय प्राप्ते रक्ष रक्ष महाबलः यत्र त्वं तिष्ठसे देव लिखितोऽक्षरपङ्क्तिभिः रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवा तत्र नाशभयं नास्ति यान्ति कर्णे जपाक्षराः शाकीभूतवेताला राक्षसा प्रभवन्ति न काले मरणं तस्य न च सर्पेण दर्शते अग्निचोरभयं नास्ति ॐ ह्रीं श्रीं घण्टाकर्णो नमोऽस्तुते ॐ नरवीर ठः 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 स्वाहा ॐ घण्टाकर्णो महावीर सर्वव्याधि विनाशकः विस्फोटक भय प्राप्ते रक्ष रक्ष महाबलः यत्र त्वं तिष्ठसे देव लिखितोऽक्षरपङ्क्तिभिः रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवा तत्र नाशभयं नास्ति यान्ति कर्णे जपाक्षराः शाकीभूतवेताला राक्षसा प्रभवन्ति न काले मरणं तस्य न च सर्पेण दर्शते अग्निचोरभयं नास्ति ॐ ह्रीं श्रीं घण्टाकर्णो नमोऽस्तुते ॐ नरवीर ठः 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 स्वाहा ॐ घण्टाकर्णो महावीर सर्वव्याधि विनाशकः विस्फोटक भय प्राप्ते रक्ष रक्ष महाबलः यत्र त्वं तिष्ठसे देव लिखितोऽक्षरपङ्क्तिभिः रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवा तत्र नाशभयं नास्ति यान्ति कर्णे जपाक्षराः शाकीभूतवेताला राक्षसा प्रभवन्ति न काले मरणं तस्य न च सर्पेण दर्शते अग्निचोरभयं नास्ति ॐ ह्रीं श्रीं घण्टाकर्णो नमोऽस्तुते ॐ नरवीर ठः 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 स्वाहा ॐ घण्टाकर्णो महावीर सर्वव्याधि विनाशकः विस्फोटक भय प्राप्ते रक्ष रक्ष महाबलः यत्र त्वं तिष्ठसे देव लिखितोऽक्षरपङ्क्तिभिः रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवा तत्र नाशभयं नास्ति यान्ति कर्णे जपाक्षराः शाकीभूतवेताला राक्षसा प्रभवन्ति न काले मरणं तस्य न च सर्पेण दर्शते अग्निचोरभयं नास्ति ॐ ह्रीं श्रीं घण्टाकर्णो नमोऽस्तुते ॐ नरवीर ठः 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 स्वाहा
ॐ घण्टाकर् महावीर सर्वव्याधिविनाशकः विस्फोटकभये प्राप्ते रक्ष रक्ष महाबलः यत्र त्वं तिष्ठसे देव लिखितोऽक्षरपङ्क्तिभिः रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवा तत्र नाशभयं नास्ति यान्ति कर्णे जपाक्षराः शाकीभूतवेताला राक्षसा प्रभवन्ति न काले मरणं तस्य न च सर्पेण दर्शते अग्निचोरभयं नास्ति ॐ ह्रीं श्रीं घण्टाकर्णो नमोऽस्तुते ॐ नरवीर ठः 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 स्वाहा ॐ घण्टाकर् महावीर सर्वव्याधिविनाशकः विस्फोटकभये प्राप्ते रक्ष रक्ष महाबलः यत्र त्वं तिष्ठसे देव लिखितोऽक्षरपङ्क्तिभिः रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवा तत्र नाशभयं नास्ति यान्ति कर्णे जपाक्षराः शाकीभूतवेताला राक्षसा प्रभवन्ति न काले मरणं तस्य न च सर्पेण दर्शते अग्निचोरभयं नास्ति ॐ ह्रीं श्रीं घण्टाकर्णो नमोऽस्तुते ॐ नरवीर ठः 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 स्वाहा ॐ घण्टाकर् महावीर सर्वव्याधिविनाशकः विस्फोटकभये प्राप्ते रक्ष रक्ष महाबलः यत्र त्वं तिष्ठसे देव लिखितोऽक्षरपङ्क्तिभिः रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवा तत्र नाशभयं नास्ति यान्ति कर्णे जपाक्षराः शाकीभूतवेताला राक्षसा प्रभवन्ति न काले मरणं तस्य न च सर्पेण दर्शते अग्निचोरभयं नास्ति ॐ ह्रीं श्रीं घण्टाकर्णो नमोऽस्तुते ॐ नरवीर ठः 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 स्वाहा ॐ घण्टाकर् महावीर सर्वव्याधिविनाशकः विस्फोटकभये प्राप्ते रक्ष रक्ष महाबलः यत्र त्वं तिष्ठसे देव लिखितोऽक्षरपङ्क्तिभिः रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवा तत्र नाशभयं नास्ति यान्ति कर्णे जपाक्षराः शाकीभूतवेताला राक्षसा प्रभवन्ति न काले मरणं तस्य न च सर्पेण दर्शते अग्निचोरभयं नास्ति ॐ ह्रीं श्रीं घण्टाकर्णो नमोऽस्तुते ॐ नरवीर ठः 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 स्वाहा ॐ घण्टाकर् महावीर सर्वव्याधिविनाशकः विस्फोटकभये प्राप्ते रक्ष रक्ष महाबलः यत्र त्वं तिष्ठसे देव लिखितोऽक्षरपङ्क्तिभिः रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवा तत्र नाशभयं नास्ति यान्ति कर्णे जपाक्षराः शाकीभूतवेताला राक्षसा प्रभवन्ति न काले मरणं तस्य न च सर्पेण दर्शते अग्निचोरभयं नास्ति ॐ ह्रीं श्रीं घण्टाकर्णो नमोऽस्तुते ॐ नरवीर ठः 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 स्वाहा
ॐ घण्टाकर्णो महावीर सर्वव्याधिविनाशकः विस्फोटकभये प्राप्ते रक्ष रक्ष महाबलः यत्र त्वं तिष्ठसे देव लिखितोऽक्षरपङ्क्तिभिः रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवा तत्र नाशभयं नास्ति यान्ति कर्णे जपाक्षराः शाकीभूतवेताला राक्षसा प्रभवन्ति न काले मरणं तस्य न च सर्पेण दर्शते अग्निचोरभयं नास्ति ॐ ह्रीं श्रीं घण्टाकर्णो नमोऽस्तुते ॐ नरवीर ठः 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 स्वाहा ॐ घण्टाकर्णो महावीर सर्वव्याधिविनाशकः विस्फोटकभये प्राप्ते रक्ष रक्ष महाबलः यत्र त्वं तिष्ठसे देव लिखितोऽक्षरपङ्क्तिभिः रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवा तत्र नाशभयं नास्ति यान्ति कर्णे जपाक्षराः शाकीभूतवेताला राक्षसा प्रभवन्ति न काले मरणं तस्य न च सर्पेण दर्शते अग्निचोरभयं नास्ति ॐ ह्रीं श्रीं घण्टाकर्णो नमोऽस्तुते ॐ नरवीर ठः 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 स्वाहा ॐ घण्टाकर्णो महावीर सर्वव्याधिविनाशकः विस्फोटकभये प्राप्ते रक्ष रक्ष महाबलः यत्र त्वं तिष्ठसे देव लिखितोऽक्षरपङ्क्तिभिः रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवा तत्र नाशभयं नास्ति यान्ति कर्णे जपाक्षराः शाकीभूतवेताला राक्षसा प्रभवन्ति न काले मरणं तस्य न च सर्पेण दर्शते अग्निचोरभयं नास्ति ॐ ह्रीं श्रीं घण्टाकर्णो नमोऽस्तुते ॐ नरवीर ठः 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 स्वाहा ॐ घण्टाकर्णो महावीर सर्वव्याधिविनाशकः विस्फोटकभये प्राप्ते रक्ष रक्ष महाबलः यत्र त्वं तिष्ठसे देव लिखितोऽक्षरपङ्क्तिभिः रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवा तत्र नाशभयं नास्ति यान्ति कर्णे जपाक्षराः शाकीभूतवेताला राक्षसा प्रभवन्ति न काले मरणं तस्य न च सर्पेण दर्शते अग्निचोरभयं नास्ति ॐ ह्रीं श्रीं घण्टाकर्णो नमोऽस्तुते ॐ नरवीर ठः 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 स्वाहा ॐ घण्टाकर्णो महावीर सर्वव्याधिविनाशकः विस्फोटकभये प्राप्ते रक्ष रक्ष महाबलः यत्र त्वं तिष्ठसे देव लिखितोऽक्षरपङ्क्तिभिः रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवा तत्र नाशभयं नास्ति यान्ति कर्णे जपाक्षराः शाकीभूतवेताला राक्षसा प्रभवन्ति न काले मरणं तस्य न च सर्पेण दर्शते अग्निचोरभयं नास्ति ॐ ह्रीं श्रीं घण्टाकर्णो नमोऽस्तुते ॐ नरवीर ठः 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 स्वाहा
ओम घंटाकर महावीर सर्वव्याधि विनाशकः विस्फोटक भय प्राप्ते रक्ष रक्ष महाबलः यत्र त्वं तिष्ठसे देव लिखितोऽक्षरपङ्क्तिभिः रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवा तत्र नाशभयं नास्ति यान्ति कर्णे जपाक्षराः शाकीभूतवेताला राक्षसा प्रभवन्ति न काले मरणं तस्य न च सर्पेण दर्शते अग्निचोरभयं नास्ति ॐ ह्रीं श्रीं घण्टाकर्णो नमोऽस्तुते ॐ नरवीर ठः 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 स्वाहा ॐ घण्टाकर महावीर सर्वव्याधि विनाशकः विस्फोटक भय प्राप्ते रक्ष रक्ष महाबलः यत्र त्वं तिष्ठसे देव लिखितोऽक्षरपङ्क्तिभिः रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवा तत्र नाशभयं नास्ति यान्ति कर्णे जपाक्षराः शाकीभूतवेताला राक्षसा प्रभवन्ति न काले मरणं तस्य न च सर्पेण दर्शते अग्निचोरभयं नास्ति ॐ ह्रीं श्रीं घण्टाकर्णो नमोऽस्तुते ॐ नरवीर ठः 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 स्वाहा ॐ घण्टाकर महावीर सर्वव्याधि विनाशकः विस्फोटक भय प्राप्ते रक्ष रक्ष महाबलः यत्र त्वं तिष्ठसे देव लिखितोऽक्षरपङ्क्तिभिः रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवा तत्र नाशभयं नास्ति यान्ति कर्णे जपाक्षराः शाकीभूतवेताला राक्षसा प्रभवन्ति न काले मरणं तस्य न च सर्पेण दर्शते अग्निचोरभयं नास्ति ॐ ह्रीं श्रीं घण्टाकर्णो नमोऽस्तुते ॐ नरवीर ठः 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 स्वाहा ॐ घण्टाकर महावीर सर्वव्याधि विनाशकः विस्फोटक भय प्राप्ते रक्ष रक्ष महाबलः यत्र त्वं तिष्ठसे देव लिखितोऽक्षरपङ्क्तिभिः रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवा तत्र नाशभयं नास्ति यान्ति कर्णे जपाक्षराः शाकीभूतवेताला राक्षसा प्रभवन्ति न काले मरणं तस्य न च सर्पेण दर्शते अग्निचोरभयं नास्ति ॐ ह्रीं श्रीं घण्टाकर्णो नमोऽस्तुते ॐ नरवीर ठः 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 स्वाहा ॐ घण्टाकर महावीर सर्वव्याधि विनाशकः विस्फोटक भय प्राप्ते रक्ष रक्ष महाबलः यत्र त्वं तिष्ठसे देव लिखितोऽक्षरपङ्क्तिभिः रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवा तत्र नाशभयं नास्ति यान्ति कर्णे जपाक्षराः शाकीभूतवेताला राक्षसा प्रभवन्ति न काले मरणं तस्य न च सर्पेण दर्शते अग्निचोरभयं नास्ति ॐ ह्रीं श्रीं घण्टाकर्णो नमोऽस्तुते ॐ नरवीर ठः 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 स्वाहा
ओम घंटाकर महावीर सर्वव्याधि विनाशकः विस्फोटक भय प्राप्ते रक्ष रक्ष महाबलः यत्र त्वं तिष्ठसे देव लिखितोऽक्षरपङ्क्तिभिः रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवा तत्र नाशभयं नास्ति यान्ति कर्णे जपाक्षराः शाकीभूतवेताला राक्षसा प्रभवन्ति न काले मरणं तस्य न च सर्पेण दर्शते अग्निचोरभयं नास्ति ॐ ह्रीं श्रीं घण्टाकर्णो नमोऽस्तुते ॐ नरवीर ठः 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 स्वाहा ॐ घण्टाकर्णो महावीर सर्वव्याधि विनाशकः विस्फोटक भय प्राप्ते रक्ष रक्ष महाबलः यत्र त्वं तिष्ठसे देव लिखितोऽक्षरपङ्क्तिभिः रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवा तत्र नाशभयं नास्ति यान्ति कर्णे जपाक्षराः शाकीभूतवेताला राक्षसा प्रभवन्ति न काले मरणं तस्य न च सर्पेण दर्शते अग्निचोरभयं नास्ति ॐ ह्रीं श्रीं घण्टाकर्णो नमोऽस्तुते ॐ नरवीर ठः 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 स्वाहा ॐ घण्टाकर्णो महावीर सर्वव्याधि विनाशकः विस्फोटक भय प्राप्ते रक्ष रक्ष महाबलः यत्र त्वं तिष्ठसे देव लिखितोऽक्षरपङ्क्तिभिः रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवा तत्र नाशभयं नास्ति यान्ति कर्णे जपाक्षराः शाकीभूतवेताला राक्षसा प्रभवन्ति न काले मरणं तस्य न च सर्पेण दर्शते अग्निचोरभयं नास्ति ॐ ह्रीं श्रीं घण्टाकर्णो नमोऽस्तुते ॐ नरवीर ठः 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 स्वाहा ॐ घण्टाकर्णो महावीर सर्वव्याधि विनाशकः विस्फोटक भय प्राप्ते रक्ष रक्ष महाबलः यत्र त्वं तिष्ठसे देव लिखितोऽक्षरपङ्क्तिभिः रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवा तत्र नाशभयं नास्ति यान्ति कर्णे जपाक्षराः शाकीभूतवेताला राक्षसा प्रभवन्ति न काले मरणं तस्य न च सर्पेण दर्शते अग्निचोरभयं नास्ति ॐ ह्रीं श्रीं घण्टाकर्णो नमोऽस्तुते ॐ नरवीर ठः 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 स्वाहा ॐ घण्टाकर्णो महावीर सर्वव्याधि विनाशकः विस्फोटक भय प्राप्ते रक्ष रक्ष महाबलः यत्र त्वं तिष्ठसे देव लिखितोऽक्षरपङ्क्तिभिः रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवा तत्र नाशभयं नास्ति यान्ति कर्णे जपाक्षराः शाकीभूतवेताला राक्षसा प्रभवन्ति न काले मरणं तस्य न च सर्पेण दर्शते अग्निचोरभयं नास्ति ॐ ह्रीं श्रीं घण्टाकर्णो नमोऽस्तुते ॐ नरवीर ठः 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 स्वाहा
ॐ घण्टाकर्णो महावीर सर्वव्याधिविनाशकः विस्फोटकभये प्राप्ते रक्ष रक्ष महाबलः यत्र त्वं तिष्ठसे देव लिखितोऽक्षरपङ्क्तिभिः रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवा तत्र राजभयं नास्ति यान्ति कर्णे जपाक्षराः शाकीभूतवेताला राक्षसा प्रभवन्ति न काले मरणं तस्य न च सर्पेण दर्शते अग्निचोरभयं नास्ति ॐ ह्रीं श्रीं घण्टाकर्णो नमोऽस्तुते ॐ नरवीर ठः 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 स्वाहा ॐ घण्टाकर्णो महावीर सर्वव्याधिविनाशकः विस्फोटकभये प्राप्ते रक्ष रक्ष महाबलः यत्र त्वं तिष्ठसे देव लिखितोऽक्षरपङ्क्तिभिः रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवा तत्र राजभयं नास्ति यान्ति कर्णे जपाक्षराः शाकीभूतवेताला राक्षसा प्रभवन्ति न काले मरणं तस्य न च सर्पेण दर्शते अग्निचोरभयं नास्ति ॐ ह्रीं श्रीं घण्टाकर्णो नमोऽस्तुते ॐ नरवीर ठः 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 स्वाहा